अथ श्री कात्यायनी स्तोत्रम्। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां कामहर्षिणीं कामकाम धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामसूत्रपूजितां कामबीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहारूपिणी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां कामहर्षिणीं कामकाम धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामसूत्रपूजितां कामबीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहारूपिणी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां
कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां कामहर्षिणीं कामकाम धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामसूत्रपूजितां कामबीजधारिणीं कामकीं कूं कैं कौं कौः ठः छः स्वाहारूपिणी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां कामहर्षिणीं कामकाम धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामसूत्रपूजितां कामबीजधारिणीं कामकीं कूं कैं कौं कौः ठः छः स्वाहारूपिणी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी
रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां कामहर्षिणीं कामकां धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामसूत्रपूजितां कामबीजधारिणीं कामकीं कूं कैं कौं कौः ठः छः स्वाहारूपिणी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां कामहर्षिणीं कामकां धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामसूत्रपूजितां कामबीजधारिणीं कामकीं कूं कैं कौं कौः ठः छः स्वाहारूपिणी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं
कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां कामहर्षिणीं कामकाम धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामश्रोत्रपूजितां कामबीजधारिणीं कामकीं कूं कैं कौं कौः ठः छः स्वाहारूपिणी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां कामहर्षिणीं कामकाम धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामश्रोत्रपूजितां कामबीजधारिणीं कामकीं कूं कैं कौं कौः ठः छः स्वाहारूपिणी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तु ते।
विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां कामहर्षिणीं कामकाम धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामश्रोत्रपूजितां कामबीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहारूपिणी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां कामहर्षिणीं कामकाम धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामश्रोत्रपूजितां कामबीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहारूपिणी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। कामबीजां कामजपानन्दां कामबीजजपतोषिता कामबीजजपासक्तां कामबीजजपसंस्तुतां
काम काम हर्षिणीं काम काम धनदां धनमानसां काम बीज जपकारिणीं काम बीज तपमानसां काम कारिणीं काम श्रोत्रपूजितां काम बीजधारिणीं काम कीं कूं कैं कौं कौः ठः छः स्वाहा रूपिणी।